सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। बालगङ्गाधरतिलकः विधिशास्त्रस्य अध्ययनं कृतवान्। यदा तदीयम् अध्ययनं समाप्तं तदा कश्चन सुहृत् तम् अपृच्छत्, तिलक, भवान् अग्रे कुत्र न्यायवादिवृत्तिं करिष्यति इति। अहं न्यायवादिवृत्तिं न करिष्यामि। प्रतिदिनं प्रतिपदम् असत्यं वक्तव्यं भवति तस्यां वृत्तौ। असत्यमेव समर्थनीयं भविष्यति अपि तत्र। एतत् सर्वं मह्यं न रोचते। एवं तर्हि किं सर्वकारीयम् उद्योगं करिष्यति भवान्? नैव, तदपि न करिष्यामि। सर्वकारस्य दासतां मह्यं न रोचते। एवं तर्हि किं क्रियते भवता? तद्विषये चिन्तयन् अस्मि। अचिरात् एव भवान् ज्ञास्यति अहं किं कुर्याम् इति अवदत् बालगङ्गाधरतिलकः। ततः अचिरात् एव तेन मित्रेण ज्ञातं यत् तिलकः कस्मिंश्चित् विद्यालये अध्यापकवृत्तिम् आरब्धवान्। तदीयं मासिकं वेतनं 3 रूप्यकाणि इति। एतत् श्रुत्वा महत् आश्चर्यम् अनुभवन् सः सुहृत् तिलकम् उपसर्प्य अपृच्छत्, भोः मित्र, किमेतत् कृतं भवता? विधिशास्त्रम् अधीत्य अपि कथम् एवं सामान्यशिक्षकवृत्तिः आश्रिता भवता? तत्रापि वेतनं 3 रूप्यकमात्रम्। एतेन अल्पवेतनेन तव जीवनं कथं प्रचलेत्? भवतः अन्त्यसंस्कारं निर्वर्तयितुमपि गृहे काश्चन वराटिकाः अपि न भवेयुः इति। तदा तिलकः उक्तवान्, मया या वृत्तिः आश्रिता सा अस्ति परमपवित्रा। इतः या तृप्तिः प्राप्येत सा अस्ति अपूर्वा। जीवननिर्वहणविषये अहम् अधिकं न चिन्तयामि। येन अहं सन्तुष्टः सः भगवान् तदर्थं काञ्चित् व्यवस्थां कुर्यात् एव। अन्त्यसंस्कारविषये अपि चिन्ता नास्ति मम। यदि गृहे कापि व्यवस्था न स्यात् तर्हि नगरपालिकाः तां व्यवस्थां करिष्यति एव इति। तिलकस्य उदात्तं चिन्तारहितं च व्यवहारं दृष्ट्वा सः सुहृत् महत् आश्चर्यम् अन्वभवत्।